सर्वेभ्यो नमः। रामं नवघनश्यामं सर्वराक्षसनाशनम् अयोध्याधिपतिं वन्दे लक्ष्मणाग्रजम् अव्ययम्। वयं एतावत्पर्यन्तं प्रतिमानाटकस्य 6 अङ्कान् अद्राक्ष्म। अद्य 7मम् अङ्कं वीक्षामहे। तत्र युद्धकाण्डस्य कथा विष्कम्भके द्वयोः सम्भाषणेनैव अस्माभिः ज्ञायते। तत्र न कापि घटना अत्र वर्ण्यते। सीतायाः अग्निप्रवेशः इति तद्विषये अत्र किमपि न कथितम्। रामः रावणं हत्वा विभीषणं लङ्कायाम् अभिषिच्य सर्वैः साकम् अयोध्यां प्रति आगतः। तत्र मध्ये कस्मिंश्चित् आश्रमे, भारद्वाजाश्रमे, तादृशे आश्रमे सः तिष्ठति। तत्रैव भरतादयः आगच्छन्ति। तत्रैव रामस्य अभिषेकः भवति इति अत्र कथा दृश्यते। एवं परिवर्तना कृता। तत्र पुष्पकविमानम् आगच्छति। अनेन पुष्पकविमानेन अयोध्यां प्रति गच्छामः इति कथा परिसमाप्यते। अयोध्या प्राप्तिः, अयोध्यायाम् अभिषेकः इति न वर्ण्यते इति मनसि निधेयम्। एवञ्च अस्य अङ्कस्य आदौ गतायाः कथायाः वर्णनार्थं मिश्रविष्कम्भकः दृश्यते। तत्र एकः संस्कृतभाषायां भाषते, अन्यः प्राकृतभाषायां भाषते इति कारणात् मिश्रविष्कम्भकः इति कथ्यते। शुद्धविष्कम्भकः इति चेत् द्वावपि यदा संस्कृतभाषायां भाष्यते तदा शुद्धविष्कम्भकः इति। यदि एकः द्वौ वा प्राकृतभाषायां सम्भाषणम् उपस्थापयतः तदा मिश्रविष्कम्भकः इति कथ्यते। अत्र ततः प्रविशति तापसः। तापसः संस्कृतभाषायां भाषते। सः आदौ कञ्चन आह्वयति। नन्दिलका नन्दिलका इति, नन्दिलका इति एकस्य नाम। हे नन्दिलका नन्दिलका। सः प्राकृतभाषायाम् उत्तरं ददाति। अय्या अहं हि आर्या अयमस्मि इति तस्य अभिप्रायः। सः प्राकृतभाषायां भाषते। अयं तापसः इदानीं कथां कथयति। नन्दिलका कुलपतिर्विज्ञापयति। आश्रमस्य सन्निधौ 10,000 छात्राः भवन्ति। यः 10,000 छात्रान् पालयति, पोषयति, अध्यापयति च सः कुलपतिः इति कथ्यते। एवञ्च कुलपतिः विज्ञापयति। किमिति? एष खलु स्वदारापहारिणं त्रैलोक्यविद्रावणं रावणं नाशयित्वा राक्षसगणविरुद्धवृत्तं गुणगणविभूषणं विभीषणम् अभिषिच्य देवदेवर्षिसिद्धविमलचारित्रां तत्र भवतीं सीतामादाय ऋक्षराक्षस वानरमुख्यैः परिवृतः सम्प्राप्तः तत्र भवान्
शरद्विमल गगन चंद्राभिरामो रामः तदद्य अस्मिन् आश्रमपदे अस्मद्विभवेन यत् संकल्पयितव्यं तत्सर्वं सज्जीक्रियताम् इति विज्ञापयति कुलपतिः इति। एवञ्च अस्य वाक्येनैव युद्धकाण्डस्य सर्वा कथा कथिता। एष खलु स्वदारापहारिणं त्रैलोक्यविद्रावणं रावणं नाशयित्वा। रावणस्य नाशः एकेनैव वाक्येन कथितः। अन्येषां राक्षसानां युद्धस्य विषये एकमपि वाक्यं न कथितम्। राक्षसगण विरुद्ध वृत्तं गुणगण विभूषणं विभीषणम् अभिषिच्य। तत्र रामः लङ्कायां विभीषणम् अभिषिषे च। सः विभीषणः कीदृशः इति चेत् राक्षसगण विरुद्ध वृत्तः। तस्य चरित्रं सर्वं राक्षसगणयोग्यं नास्ति, अपि तु मुनियोग्यं वर्तते। तस्मात् राक्षसगणविरुद्धवृत्तं गुणगणविभूषणम् इति। बहवः गुणगणाः एव तस्य विभूषणानि अलङ्करणानि। तादृशं विभीषणम् अभिषिच्य देवदेवर्षिसिद्धविमलचारित्रां तत्र भवतीं सीताम् आदाय। अत्र सूच्यते विमलचारित्राम् इत्यनेन सा अग्निपरीक्षायाम् उत्तीर्णा इति सूच्यते इति प्रतिपाद्यते। सीताम् आदाय ऋक्ष राक्षसवानरमुख्यैः। ऋक्षाः भल्लूकाः, वृक्षशब्दस्य भल्लूकः इत्यर्थः। जाम्बवत् आदयः। तस्मात् ऋक्ष राक्षसाः विभीषणस्य अनुचराः, वानराः सुग्रीवादयः मुख्यैः परिवृतः सम्प्राप्तः तत्र भवान् शरद्विमल गगन चन्द्राभिरामः। शरत्काले आकाशं विमलं भवति, तदानीं तत्र मेघाः न भवन्ति इति प्रसिद्धिः। इदानीं तथा नास्ति, किन्तु तथा प्रसिद्धिः आसीत्। तस्मात् शरद्विमल गगन चंद्र इव अभिरामः चंद्राभिरामः रामः संप्राप्तः। तदद्य अस्मिन् आश्रमपदे अस्मद्विभवेन यत् संकल्पयितव्यम्। इदानीं गृहं प्रति महानुभावाः आगमिष्यन्ति, मुख्यमन्त्री आगमिष्यति, प्रधानमन्त्री आगमिष्यति। तथापि वयं किं कर्तुं शक्नुमः? अस्मद्विभवानुसारेण सत्कारं कुर्मः। सः राजा इति वयं किं कर्तुं शक्नुमः? तस्मात् आश्रमस्य यावान् विभवः अस्ति तदनुसारेण अतिथिसत्कारः कर्तव्यः। यत् संकल्पयितव्यं तत्सर्वं सज्जीक्रियताम् सिद्धीक्रियताम् इति। दन्दिलकः वदति, आर्या सर्वं सज्जीकृतं, किन्तु सर्वं सज्जीकृतं, सर्वं सिद्धमेव वर्तते, किन्तु संशयं सूचयति। किमेतत् इति तापसः, तव वाक्ये सन्देहः इति दृश्यते, किमर्थम्? अत्र विभीषणसम्बन्धिनो राक्षसाः, रामस्य परिवारे इदानीं विभीषणसम्बन्धिनः राक्षसाः अपि भवन्ति। तेषां भक्षणनिमित्तं कुलपतिः प्रमाणम्। ते किं किं खादन्ति इति वयं न जानीमः। वयं किं कर्तुं शक्नुमः? कुलपतिः एव प्रमाणं। सः यद् वदति, अस्माकम् आश्रमे पशुवधादिकं नास्ति, किन्तु ते राक्षसः, मांसभक्षिणः।
किमर्थम् इति पुनः पृच्छति तापसः। ते खलु खादन्ति। तत्र मांसमिति स्पष्टतया वचनेन न उक्तं, किन्तु ते खादन्ति। इदानीं भवान् पिबति किम् इति पृच्छामः चेत् तत्र जलं दुग्धमिति न अभिप्रायः। पानं करोति इति ब्रूमः चेत् मद्यपानं करोति इत्येव अर्थः। तथा ते खलु खादन्ति अलमलं सम्भ्रमेण। विभीषणविधेयः खलु राक्षसः। इदानीं राक्षसानां राजा विभीषणः, तस्य विधेयाः सन्ति सर्वे। अतः तादृशं किमपि अत्र न अपेक्षन्ते। नमो राक्षससज्जनाय इति तद्विषये अयं नन्दिरकः वदति, तस्मै नमः। सः राक्षसः सन्नपि सज्जनः, अतः अस्माकं समस्या न भविष्यति। तदा तापसः पश्यति, तत्र राघवः रामः आगतः इति। अये अयमत्र भवान् राघवः पूज्यः रामः अत्र आगतः। एषः जय नरवर जेयः स्याद्वितीयस्तवारिः तव भवतु विधेया भूमिरेकातपत्रा इति मुनिभिरनेकैः स्तूयमानः प्रसन्नैः क्षितितलमवतीर्णो मानवेन्द्रो विमानात्। तत्र तावत्पर्यन्तं श्रीमद् रामायणे तथैव वर्तते। रामः यदा आगच्छति तदा विमानेन साक्षात् अयोध्यां नागच्छति। मध्ये भरद्वाजाश्रमे स्थित्वा गुहेन साकं सम्भाष्य तदनन्तरम् आगच्छति। तथैव अत्र विमानेन अयम् अवतीर्णः, विमानात् अवतीर्णः। जय नरवर जेय स्यात् द्वितीयस्तवारिः। तव हरिः प्रथमः हरिः रावणः जितः। यदि अन्यः कोऽपि वर्तते सः अपि जेयः स्यात्, जेतव्यः भविष्यति। तव भवतु विधेया भूमिरेकातपत्रा। एकातपत्रं जगतः प्रभुत्वम् इति रघुवंशेऽपि। तत्र केवलं राजानः श्वेतातपत्रं धारयितुं समर्थाः, अन्येषाम् अधिकारः नास्ति। श्वेतातपत्रम् इदानीं तादृशम् आतपत्रम् अस्यां भूमौ एकमेव श्वेतातपत्रं भवतु। भूमिः एकातपत्रा तव भवतु विधेया इति मुनिभिः अनेकैः प्रसन्नैः स्तूयमानः मानवेन्द्रः नरेन्द्रः रामः विमानात् क्षितितलम् अवतीर्णः अवततार, अत्र आगतः। जयतु भवान् जयतु इति मिश्रविष्कम्भकः। मिश्रविष्कम्भकस्य उद्देशः युद्धकाण्डस्य कथायाः कथनं, रामस्य आश्रमं प्रति आगमनस्य सूचनम् इति। तदा रामः दृश्यते रङ्गे। भोः समुदितबलवीर्यं रावणं नाशयित्वा जगति गुणसमग्रां प्राप्य सीतां विशुद्धां वचनमपि गुरूणाम् अन्तशः पूरयित्वा मुनिजनवनवासं प्राप्तवानस्मि भूयः इति समग्रां कथाम् अयमपि कथयति। समुदितबलवीर्यं रावणं नाशयित्वा। रावणः दुर्बलः शत्रुः, समुदितबलवीर्यः, तादृशं रावणं नाशयित्वा जगति गुणसमग्रां विशुद्धां सीतां प्राप्य। विशुद्धाम् इत्यनेन प्रायशः
अग्निशुद्धामिति सूचयति इति भाति। वचनमपि गुरूणाम् अन्तशः पूरयित्वा गुरूणां पित्रादीनां वचनम् आन्तम् अन्तं यावत् पूरयित्वा मुनिजन वनवासम् आश्रमं भूयः प्राप्तवान् अस्मि। तापसीनाम् अभिवन्दनार्थम् अभ्यन्तरं प्रविष्टा चिरायते खलु मैथिली। मैथिली तत्र आगता, पूर्वं तत्रैव सापि वसति स्म खलु, अतः बहूनां परिचिता वर्तते तापसीनां। ताः तापसीः सम्भाषयितुं सा अन्तर्गता। चिरायते दीर्घकालं तत्र यापयति इत्यर्थः। चिरायते आङ्ग्लभाषायां डिले डिले इत्यर्थः। सः चिरायते, he is making delay इत्यर्थः। चिरायते खलु मैथिली विलोक्य अये इयं वैदेही। ततः वैदेही आगच्छति। सखीति सीतेति च जानकीति यथा वयः स्निग्धतरं स्नुषेति तपस्विदारैर्जनकेन्द्रपुत्री सम्भाष्यमाणा समुपैति मन्दम्। तत्र गोपीभिः साकं सम्भाषमाणा आगच्छति, अतः मन्दम् आगच्छति। तत्र एका अत्र एका इति भाषन्ते, अतः मन्दमेव आगच्छति। ताः तापस्यः वयोनुगुणं भाषन्ते। तस्याः समानवयसः ये भवन्ति ते सखी, किञ्चित् अल्पवयसः सीता इति, जानकी इति। याः तापस्यः वृद्धाः ताः स्नुषा इति। इत्थं विविध नामभिः विविध शब्दैः ताम् आह्वयन्ति। स्निग्धतरं स्नुषेति। तपस्वी दारैः, दारशब्दः पत्नीवाचकोऽपि सदा पुल्लिङ्गे भवति, बहुवचने भवति। अतः तपस्वी दारैः जनकेन्द्रपुत्री सम्भाष्यमाणा समुपैति मन्दम्। ततः प्रविशति सीता तापसी च। तापसी वदति, हला एष ते कुटुम्बिकः, एष ते भर्ता कुटुम्बिकः, उपसर्प एनम्। न शक्यं त्वाम् एकाकिनीं प्रेक्षितुं। रामं विना सीता, सीतां विना रामः इति एकाकी रूपेण द्रष्टुमेव न शक्यते। अतः त्वाम् एकाकिनीं प्रेक्षितुं न शक्यं, भर्तुः समीपं गच्छ। अद्यापि अविश्वसनीयमिव मे प्रतिभाति। रावणेन नीता सीता तत्र अशोकवने दीर्घकालं उषितवती। परितः राक्षस्याः, कदाचन रावणस्य दर्शनम् इति तत्सर्वम् अनुभूय इदानीम् अहं स्वतन्त्रः अस्मि, राममेव प्रत्यक्षतः पश्यामि, तेन साकं तिष्ठामि इति विश्वसितुमेव न शक्यते। अद्यापि अविश्वसनीयमिव मे प्रतिभाति। जयत्वार्यपुत्रः मैथिली अपि जानासि पूर्वाधिष्ठानम् अस्माकं जनस्थानम् आसीत्। त्वं जानास्येव पूर्वम् अस्माकम् अधिष्ठानं तस्य स्थलस्य नाम जनस्थानम् इति। दण्डकारण्यस्य मध्यभागे किञ्चित् स्थलं
जनस्थानम् इति कथ्यते स्म। रामायणेपि तथैव वर्तते, जनस्थानम् इति आसीत्। अप्यत्र ज्ञायन्ते पुत्रकृतकाः वृक्षाः। तत्र प्रीत्या कांश्चित् वृक्षकान् सीता आरोपितवती भूमौ। अपि ते इदानीं ज्ञायन्ते? जानामि जानामि, अवलोकितपत्रकाः उल्लोकयितव्याः इदानीं संवृत्ताः। यदा तावत् सीता तेषां तत्र रोपणम् अकरोत् तदा अधस्तात् अवलोकयितव्याः आसन्। इदानीं तु उन्नताः जाताः, उल्लोकयितव्याः सन्ति, उपरि द्रष्टव्याः सन्ति। पत्रकाः उल्लोकयितव्याः इदानीं संवृत्ताः। एवमेतत् निम्नस्थलोत्पादको लोकः। कालः कालः निम्नं करोति, उन्नतं करोति, एतादृश विशेषान् उत्पादयति खलु। मैथिली अपि उपलभ्यते अस्य सप्तपर्णस्य अधस्तात् शुक्लवाससं भरतं दृष्ट्वा परित्रस्तं मृगयूथम् आसीत्। तत्र भरतः यदा आगतः तदा सः शुक्लवासः आगतः, शुभ्र वस्त्रधारी आगतः, शुक्लवासः आगतः। अरण्यस्य मृगाणां परिचिताः सर्वे तापसाः काषायवर्ण वस्त्रधारिणः, शुक्लवस्त्रधारिणः न भवन्ति। अतः शुक्लवस्त्रधारिणं भरतं दृष्ट्वा ते भीताः, पशवः भीताः। यदा अस्माकं परिचितं वस्त्रमेव धारयित्वा कश्चित् आगच्छति तदानीम् अस्माकं भीतिः न जायते। यदि कदाचित् अस्माकं गृहे योधवस्त्रधारी आगच्छति तदानीं भीतिः जायते। किमर्थमेषः आगतः, आयुधसहितः आगतः इति अस्माकं भीतिः जायते। एवमेव मृगाणां हरिणादीनां भीतिः जायते। एवम् एतादृश इदानीमपि तथैव केषुचित् दूरस्थेषु ग्रामेषु यदि कश्चन पत्तनयोग्यं वस्त्रं धारयित्वा आगच्छति तदानीं तेषां किमर्थम् आगतः अयम् इति शङ्का जायते। अतः परित्रस्तं मृगयूथमासीत्। आर्यपुत्र दृढं खलु स्मरामि, तं क्षणम् इदानीमपि स्मरामि, दृढं स्मरामि। अयं तु तपसः साक्षिभूतो महाकच्छः। अत्र अस्माभिः आसीनैः तातस्य निवपनक्रियां चिन्तयद्भिः काञ्चन पार्श्वो नाम मृगो दृष्टः। अत्र महाकच्छः इति स्थलविशेषः। इदानीमपि गुजरातप्रदेशे कच्छ इति प्रदेशः वर्तते, तादृश महाकच्छः। नः अस्माकं तपसः साक्षीभूतः, प्रतिदिनं पश्यति स्म। अत्र अस्माभिः आसीनैः तातस्य निवपनक्रियां चिन्तयद्भिः कथं तस्य श्राद्धं कर्तव्यम् इति आलोचनां कुर्वद्भिः अस्माभिः तदा तत्र काञ्चन पार्श्वः नाम मृगः दृष्टः इति पूर्वाङ्केषु कथितं स्मरय। तथा दृष्टः इति। आर्यपुत्र मा खलु एवं भणितुं तादृशं किमपि न वक्तव्यं, मम पुनः भीतिः जायते। काञ्चन मृगः, तस्य ग्रहणाय रामस्य गमनं, तदानीं रावणेन सीतायाः अपहरणम् इति मम भीतिम् उत्पादयति। तस्मात् तादृशं वचनेनापि न कथयतु।
अलवलं सम्भ्रमेण अतिक्रान्तः खलु एष कालः। सः कालः अतिक्रान्तः, पूर्वं गतः। अतः इदानीं सम्भ्रमेण अलं, सम्भ्रमः मा भूत्। अलं खल्वो प्रतिषेधयो प्राचान्त्वा इति अलम् इति प्रतिषेधं सूचयति। अये कुतो न खलु वेणुः समुत्पतति लोध्रसमानगौरः सम्प्रावृणोति च दिशः पवनावधूतः शङ्खध्वनिश्च पटः स्वनधीरनादैः सम्मूर्च्छितो वनमिदं नगरीकरोति। तत्र भरतः मातृभिः साकं शत्रुघ्नेन साकम् अयोध्यातः रामस्य आगमनवार्तां श्रुत्वा स्वयम् आगतः। तस्य सेना तेन साकम् आगच्छति खलु, अश्वाः रथाः। तेन कारणेन तत्र महती धूलिः उत्थिता। अतः वदति रेणुः समुत्पतति। रेणुः नाम धूलिः। रेणुर्द्वयोस्त्रियाम्भु स्त्रियाम्भूः कांसुर्ना न द्वयो रजः इत्यवरः। तत्र अमरसिंहस्य कथां कथयन्ति। सः लिखितवान् अमरकोशम्। अयं कोशः लोके प्रचारणीयो वा न वा इति तस्य संशयः। यः तु लिखितः तत्र सर्वं सम्यक् वर्तते इत्यत्र किं प्रमाणम्? सर्वान् पृच्छति पंडितान्, परीक्ष्य कथ्यताम्। सर्वेषामपि भीतिः कोशस्य विषयः। अस्माकं तत्र धैर्यं कथम्? एतद् युक्तम् एतद् भगवान् वेदव्यास एव प्रष्टव्यः इति सत्यं। सः क्व दृश्यते? व्यासपूर्णिमा दिने सः स्नानार्थं गंगायाः व्यासघट्टे आगमिष्यति। तत्र गत्वा पश्य इति। सः तत्र गतः ब्राह्मे मुहूर्ते। व्यासः आगतः, दृष्ट्वा पादयोः पतति। किं कारणं, किमर्थं किमर्थम् इति पृच्छन्ति महर्षयः। अतः अयम् अमरसिंहः वदति मया अयं नामलिङ्गानुशासनाख्यः कोशः विरचितः। दृष्ट्वा एतत् परीक्षणीयम्। अतः भवतां पादयोः पतितोऽस्मि। पादधूलिः अत्र मया शिरसि गृहीता। तव कोशे धूलेन विषये किं लिखितम् इति पृच्छति व्यासः। अमरसिंहो वदति रेणुर्द्वयोः स्त्रियां धूलिः पांसुर्ना न द्वयो रजः। चत्वारि पदानि सन्ति। रेणुशब्दः द्वयोः स्त्रीलिङ्गे पुल्लिङ्गे च प्रयोक्तुं शक्यते। रेणुर्द्वयोः स्त्रियां धूलिः, धूलिः इति पदं केवलं स्त्रीलिङ्गे प्रयुज्यते। पांसुः न, पांसु शब्दस्यापि धूलिः इत्येव अर्थः। किन्तु पांसु शब्दः न पुमान् पुल्लिङ्गे एव वर्तते। न द्वयोः रजः, रजशब्दस्यापि धूलिः इत्यर्थः। किन्तु सः द्वयोः स्त्रीपुंसयोः न, केवलं नपुंसकलिङ्गे वर्तते इति लिखितम्। प्रचारितां कोशः इति व्यासेन अनुज्ञातम् इति। रेणुः समुत्पतति लोध्रसमानगौरः। लोध्रं नाम पुष्पविशेषः। तत्समानं गौरवर्णत्वं
अस्य रेणोः वर्तते। तत्र गौरवर्णः गौरी इति ब्रूमः चिद्गौरादिभ्यश्च इति सूत्रेण गौरशब्दात् स्त्रियां ईप् भवति गौरी। गौरवर्णः इति न केवलं श्वेतवर्णः न च रक्तवर्णः किन्तु अनयोः मिश्रीभूतः वर्णः गौरवर्णः इति कथ्यते। अतः रेणोः तादृशः वर्णः। रेणुः समुत्पतति लोब्धसमानगौरः सम्प्रावृणोति च दिशः पवनावधूतः। पवनावधूतः रेणुः दिशः प्रकुभः सम्प्रावृणोति व्याप्नोति। शंखध्वनिश्च पटः स्वनधीरनादैः सम्मूर्छितः वनमिदं नगरीकरोति। शंखस्य ध्वनिः शंखध्वनिः तत्र पटः स्वनधीरनादैः। पटहाः इति वाद्यविशेषः कन्नडभाषायां तमटे इत्यादि कथ्यते। पटः पटहानां यः स्वनः शब्दः तद्धीरनादैः सम्मूर्छितः व्याप्तः इत्यर्थः। पूर्णतया यदा व्याप्नोति तत् संगीतशास्त्रे मूर्छना इति कथ्यते। अस्य स्वरस्य मूर्छना व्याप्तिः इत्यर्थः। सम्मूर्छितो वनमिदं नगरीकरोति। अनगरं नगरं सम्पद्यमानं करोति नगरीकरोति च्युप्रत्ययः। सम्पद्य कर्तरिच्युः इति सूत्रेण च्युप्रत्ययः नगरीकरोति। तत्र वनं तावत् अन्यथा वर्तते। इदानीम् एतादृशसेनायाः आगमनेन एतादृशशब्दानां तत्र मेलनेन इदं नगरं सम्प्राप्तं नगरं सम्पन्नम्। अतः नगरीकरोति सेना। तदा लक्ष्मणः प्रविशति वदति जयत्वार्यः आर्यान् अयं सैन्येन महता त्वद्दर्शनसमुत्सुकः मातृभिः सह सम्प्राप्तो भरतो भ्रातृवत्सलः। रामायणस्य लक्ष्मणः अन्यथा भासस्य नाटके लक्ष्मणः अन्यथा। अत्र भरतेन साकम् अस्य विश्वासः एव वर्तते। अयं भ्रातृवत्सलः भरतः महता सैन्येन मातृभिः सह त्वद्दर्शनसमुत्सुकः सम्प्राप्तः। एवञ्च भ्रातृवत्सलः इति वर्तते। वत्सांसाभ्यां कामबले इति सूत्रं वर्तते। वत्सं कामयते इति वत्सला। वत्सं कामयते इति वत्सलः वत्सः शिशुः। तत्र प्रीतिः यस्य वर्तते सः वत्सलः इति। एवं भ्रातरि तस्य तादृशी प्रीतिः वर्तते। भ्रातृवत्सलः भरतः त्वद्दर्शनसमुत्सुकः। त्वद्दर्शनाय औत्सुक्यं वहन् अयमागतः महता सैन्येन साकं मातृभिः सह। मातृभिः इति वदति। तिस्रः वर्तन्ते मातरः कौसल्या सुमित्रा कैकेयी इति तिस्रः। तस्मात् बहुवचनं प्रयुक्ते। मातृभिः सह सम्प्राप्तः भरतो भ्रातृवत्सलः। वत्सा लक्ष्मण किमेवं भरतः प्राप्तः आर्य अथ किम्। अथ किम् इत्यस्य अवश्यं तथा इत्यर्थः। मैथिली श्वश्रूजनपुरोगं भरतम् अवलोकयितुं विशालितां चक्षुः। इदम् एतादृशं वाक्यं पूर्वमपि द्विः दृष्टं। यदा भरतः आगच्छति तदा तस्य दर्शनाय चक्षुः विशालीक्रियताम् इति वचनं वर्तते। विशालीक्रियतां तव चक्षुः। आर्यपुत्र एष्टव्ये काले भरतः आगतः। इष्टधातोः रूपं यदि इच्छाविषयं यः इच्छाविषयः तादृशे काले अयं भरतः आगतः। ततः प्रविशति भरतः स
समातृकः मातृभिः सह वर्तते इति समातृकः ऋकारान्तः शब्दः यदा समासस्य उत्तरावयवः भवति तदा कप् प्रत्ययः भवति बहुव्रीहि समासे तस्मात् अत्र बहुव्रीहि समासः समातृकः सभ्रातृकः इत्यादि भरतः वदति तैस्तैः प्रवृद्धविषयैर्विषमै विमुक्तं मेघैर्विमुक्तममलं शरदीव सोमम् आर्या सहायम् अहमद्य गुरुं दिदृक्षुः प्राप्तोऽस्मि तुष्टहृदयः स्वजनानुबद्धः। तेन समस्ता वार्ता ज्ञाता भरतेन। रामः रावणं हत्वा सीतया साकं लक्ष्मणेन साकम् अयोध्याम् आगच्छति इति अतः एवं वदति तैस्तैः प्रवृद्धविषयैः विषमैः विमुक्तं बहुधा प्रवृद्धाः विषमाः विषयाः अरण्यजीवनं न सुलभं तत्र राक्षसाः हिंस्राः प्राणिनः सर्वं वर्तते अतः तादृशैः विषमैः विषयैः इदानीं विमुक्तः श्रीरामः सः कथं वर्तते इति उपमां ददाति मेघैर्विमुक्तममलं शरदीव सोमं शरदि शरत्काले शरद ऋतौ सोमः चन्द्रः मेघैः यथा विमुक्तः तथा मेघैर्विमुक्तम् अमलं शरदीव सोमम् आर्या सहायम् आर्या इति सीता आर्या सहायम् अहम् अद्य गुरुं ज्येष्ठभ्रातरम् इत्यर्थः दिदृक्षुः द्रष्टुम् इच्छुः दिदृक्षुः प्राप्तोऽस्मि तुष्टहृदयः सन्तृप्तमनाः आगतः अहं स्वजनानुबद्धः स्वजनैः सर्वैः युक्तः अहम् आगतः इति निवेदयति। रामः सर्वान् पश्यति आदौ मातरः नमस्कार्याः तस्मात् अम्बाः अभिवादये अम्बाः इति बहुवचनम् अम्बा अभिवादये इति एका वर्तते अम्बा अभिवादये अम्बाः अभिवादये तिस्रः प्रति अभिवादये जाता चिरञ्जीवा दिष्ट्या वर्धामहि अवसितप्रतिज्ञं त्वां कुशलिनं सह बद्ध्वा प्रेक्ष्य वयं दिष्ट्या वर्धामहे दिष्ट्या सुदैवेन वर्धामहे किमर्थं वर्धामहे इति वदति अवसितप्रतिज्ञं त्वां प्रेक्ष्य अवसिता प्रतिज्ञा येन सह येन प्रतिज्ञा पूरिता तादृशं भवन्तं द्रष्टुं कुशलिनं अत्रापि कुशलमेव मुख्यं प्राणिनां बुद्ध्वा सह तथा च सीतायाः अपि कोऽपि अपायः न जातः इति सीतया साकम् आगतं भवन्तं प्रेक्ष्य वयं वर्धामहे अनुगृहीतोऽस्मि इति वदति। लक्ष्मणः अपि पादयोः पतति अम्बाः अभिवादये जाता चिरं जीवा अनुगृहीतोऽस्मि सीता आर्याः वन्दे आर्याः वन्दे इति संस्कृतभाषायां सा तु प्राकृतं वदति अतः अय्या वन्दामि इति प्राकृतभाषायाम् आत्मनेपदं नास्ति सर्वेषामपि धातूनां तत्र परस्मैपदमेव अतः वन्दामि इति प्राकृतभाषायाम् अनुगृहीतास्मि आर्य अभिवादये भरतोऽहमस्मि इति भरतः आत्मानं निवेद्य भ्रातरं रामं वन्दते एकी हि वत्स इक्ष्वाकुकुमार स्वस्ति
आयुष्मान भव। तस्य प्रीतिः द्विर्वचनेन ज्ञायते। ये ह्येहि वत्सा, ये हि वत्सा इति न, ये ह्येहि वत्सा इति। इक्ष्वाकुकुमारः स्वस्ति आयुष्मान भव। वक्ष प्रसारय कवाटपुटप्रमाणम् आलिङ्गवां सुविपुलेन भुजद्वयेन उन्नामयाननमिदं शरदिन्दुकल्पं प्रह्लादय व्यसनदग्धमिदं शरीरम्। इदं पद्यं चतुर्थे अंकेपि पूर्वमासीत्, चतुर्थे अंकेपि आसीत्। भरतरामयोः सङ्गमनवेलायां तदेव वदति। कवाटपुटप्रमाणम्, कवाटं नाम द्वारं, द्वारपुटप्रमाणं विशालं तव वक्षः प्रसारय। माम् आलिङ्ग सुविपुलेन भुजद्वयेन, द्वाभ्यामपि बाहुभ्यां माम् आलिङ्ग। उन्नामयाननमिदं, नमस्कारार्थं तेन मुखम् अवनमितम्, अतः उन्नामय। उन्नामयाननमिदं शरदिन्दुकल्पं, शरत्कालस्य चन्द्रः शुद्धः पूर्णः भवति, अतः तत्कल्पं तत्समानम् इति अर्थः। कल्पम् इति प्रत्ययः। ईशदूनः शरदिन्दुः शरदिन्दुकल्पः, तं शरदिन्दुकल्पं प्रह्लादय व्यसनदग्धम् इदं शरीरम्। अनुगृहीतोऽस्मि आर्य अभिवादये, भरतोऽहमस्मि इति सीतां वन्दते। सा वदति आर्यपुत्रेण चिरसञ्चारी भव। दीर्घकालम् आर्यपुत्रेण रामेण साकं त्वमपि अस्मिन् लोके जीव। पूर्वमेव मया उक्तं, श्रीमद् रामायणे भरतः जायान्, लक्ष्मणः कनीयान्, अपि तु भासस्य नाटके लक्ष्मणः एव जायान्, अल्पेन वयसा भरतः कनीयान्। अतः भरतः लक्ष्मणस्य पादौ गृह्णाति, लक्ष्मणः आशीर्वदति, ये ह्येहि वत्स दीर्घायुर्भव, परिष्वजस्व मां, परिष्वजस्व गाढं, परिष्वजस्व इत्यस्य आलिङ्ग इत्यर्थः। माम् आलिङ्ग, आलिङ्गति। अनुगृहीतोऽस्मि आर्य, प्रतिगृह्यतां राज्यभारः। तदर्थमेव 14 वर्षाणि अहं प्रतिपालितवान्। रामः आगच्छतु, तस्य राज्यस्य भारं तस्य स्कन्धयोः आरोपयिष्यामि इति। स्वीक्रियताम् अयं राज्यभारः। वत्सा कथमिव, किमर्थं त्वयैव राज्यभारः वोढुं शक्यते, किमर्थं माम् आगृह्णासि? प्रायशः तस्य मनसि वर्तते, तव माता कैकेयी भरत एव राजा भवतु इति उक्तवती। तस्याः मनसि भरत एव अनुवर्तयतु राज्यभारं। 14 वर्षाणि गतानि, रामः आगतः, रामः क्वचित् तिष्ठतु, किन्तु सिंहासने भरत एव वर्तताम् इत्याशा भवेत् इति कृत्वा कथमिव, किमर्थम् एवं वदसि? तदा कैकेयी स्पष्टीकरोति, जाता चिराभिलषितः खल्वेष मनोरथः। ममापि मनोरथः रामः आगच्छतु, सः सिंहासनम् आरोहतु इत्येव आसीत्। चिरकालम् अभिलषितः अयं मनोरथः, तं मनोरथं पूरय। तदा शत्रुघ्नः अपि तत्र प्रविशति। विविधैर्व्यसनैः क्लिष्टम् अक्लिष्टगुणतेजसं द्रष्टुं मे त्वरते बुद्धि रावणान्तकरं गुरुम्। अयं रामः विविधैः व्यसनैः क्लिष्टः, अनेकेषु कष्टेषु पतितः, किन्तु तस्य गुणतेजः अक्लिष्टमेव वर्तते।
रामः इत्यपि कष्टे पतितः, तथापि तस्य गुणः, तस्य तेजः पूर्ववदेव वर्तते। तस्मात् अक्लिष्टगुणतेजसं तादृशं रावणान्तकरं, रावणस्य अन्तः रावणान्तस्य करः, करोति इति करः, तस्मात् रावणान्तकरं गुरुं द्रष्टुं मे बुद्धिः त्वरते। बुद्धि इति दीर्घः वर्तते तत्र। द्रष्टुं मे त्वरते बुद्धिः रावणान्तकरं गुरु। बुद्धिः रावणान्तकरं, तत्र ससविशोरुः इति बुद्धिर्रावणान्तकरम् इति भवति। द्वौ रेफौ बुद्धिर्रावणान्त, द्वौ रेफौ इति श्रूयते, तत् श्रवणयोः कर्कशतां कार्कश्यम् उत्पादयति। अतः व्याकरणेन रोरि इति सूत्रं कृत्वा रेफात् रेफे परे पूर्वरेफस्य लोपः स्यात्। एवं एकः रेफः लुप्तो भवति। ढलोपे पूर्वस्य दीर्घोणः इति सूत्रेण यदा एवं रेफः लुप्तो भवति तदा पूर्वस्य अचः स्वरस्य दीर्घो भवति। तस्मात् बुद्धिरावणान्तकरं गुरुं इति वदति। पदविभागे कर्तव्ये बुद्धिः रावणान्तकरं गुरुम् इत्येव कर्तव्यम्। आर्य शत्रुघ्नोः अभिवादये। ये हि वत्स स्वस्ति आयुष्मान् भव, अनुगृहीतोऽस्मि। आर्ये अभिवादये इति सीताम् अभिवदते। वत्स चिरं जीव, अनुगृहीतोऽस्मि। आर्य अभिवादये इति लक्षणमपि वदते। स्वस्ति आयुष्मान् भव, अनुगृहीतोऽस्मि। आर्य एतौ वसिष्ठवामदेवौ सह प्रकृतिभिः अभिषेकं पुरस्कृत्य त्वद्दर्शनम् अभिलषतः। वसिष्ठः वामदेवः इति ऋषिद्वयम्। एतौ द्वावपि ऋषी वेदेषु श्रूयते। वसिष्ठस्य सूक्तान्यपि सन्ति, वामदेवस्यापि सूक्तानि सन्ति। सो वसिष्ठवामदेवौ सह प्रकृतिभिः, प्रकृतिभिः सह, प्रकृतिशब्दस्य प्रजाः इत्यर्थः। प्रजाभिः सह प्रकृतिभिः अभिषेकं पुरस्कृत्य त्वद्दर्शनम् अभिलषतः, इच्छतः। तीर्थोदकेन मुनिभिः स्वयमाहृतेन नाना नदी नदगतेन तव प्रसादात् इच्छन्ति ते मुनिगणाः प्रथमाभिषिक्तं द्रष्टुं मुखं सलिलसिक्तम् इवारविन्दम्। एते सर्वे जनाः इच्छन्ति, मुनिगणाः इच्छन्ति तव प्रथमाभिषेकम् अथवा त्वां प्रथमाभिषिक्तं द्रष्टुम् इच्छन्ति। ते मुखं द्रष्टुम् इच्छन्ति। ते तीर्थोदकेन स्वयम् आहृतेन मुनिभिः अत्र आगतम्। मुनयः तीर्थं गतवन्तः। तीर्थशब्दस्य पूज्यः मनुष्यः, गुरुः, नदी, पवित्रस्थलम् इति बहवः अर्थाः सन्ति। अत्र तीर्थशब्देन नदी गृह्यते। तीर्थस्य उदकं, नदीनाम् उदकं। नाना नदीभ्यः एते जलम् आहृतवन्तः। नाना नदी नदगतेन इति वदति। नदाः अपि सन्ति, नद्यः अपि सन्ति। ब्रह्मपुत्रः नदः, पुल्लिङ्गे एव सः प्रयुज्यते। एवं शोणः, सोन् इति इदानीं कथ्यते इति भाषा। शोणः इति शोणाभिधानेन नदेन निर्वर्तित प्रत्यूषकृत्यः इति चतुरामायणे भवति।
शोणः इति पुल्लिङ्गे प्रयुज्यते, नदः इति। तादृश नदीभ्यः नदेभ्यश्च जलम् आहृतवन्तः। नाना नदी नदगतेन तीर्थोदकेन तव प्रसादात् इच्छन्ति तव मुखं द्रष्टुं। प्रसादः प्रसन्नता अनुग्रहः इत्यर्थः। तव अनुग्रहात् मुनिगणाः प्रथमाभिषिक्तं मुखं द्रष्टुम् इच्छन्ति। तत् कथं वर्तते इति चेत् सलिलसिक्तम् अरविन्दम् इव। कमलं जलेन सिक्तं यादृशं भवति तादृशं तव मुखं पट्टाभिषेक जलेन सह तादृशं द्रष्टुम् इच्छामः। पट्टशब्दः पत्रशब्दस्य तद्भवशब्दः। पत्रं पट्टा इति। इदानीं कृषिभूमिः वर्तते, तद्विषये पट्टा इति दीयते, पत्रं दीयते इत्यर्थः, पत्रे लिखितम्। तस्मिन् काले किं कुर्वन्ति स्म? राज्ञः अभिषेकः इति चेत् तत्र एकस्मिन् पत्रे कोसलराज्यस्य महाराजः इत्यादिकं लिखित्वा तत् पत्रं तस्य अलिके फणायां तत्र कृत्वा तदुपरि अभिषेकं कुर्वन्ति स्म। अतः तत् पत्राभिषेकम् इति। तदेव इदानीं पट्टाभिषेकः इत्येव संस्कृतभाषायामपि तथा उपयुज्यते। प्रथमाभिद्रष्टुं मुखं सलिलसिक्तमिवारविन्दम्। कैकेयी वदति गच्छ जाता अभिलष अभिषेकम् अङ्गीकुरुष्व अभिषेकम्। मम तत्र कोऽपि विरोधः नास्ति। वस्तुतः अहं तवैव अभिषेकम् अभिलषितवती, किन्तु तादृश कारणविशेषात् तव पितुः यः शापः आसीत् तस्मात् शापात् रामस्य कापि हानिः मा भूत् इति कृत्वा त्वाम् अहम् अरण्यं प्रेषितवती। अतः ममापि इदमिष्टमेव अङ्गीकुरुष्व यदाज्ञापयत्यम्बा इति अभ्युपगच्छति श्रीरामः। तदा नेपथ्ये जनाः घोषयन्ति जयतु भवान्, जयतु स्वामी, जयतु महाराजः, जयतु देवः, जयतु भद्रमुखः, जयत्वार्यः, जयतु रावणान्तकः इति तस्य अभिषेकार्थं सर्वेपि घोषं कुर्वन्ति। जयतु भद्रमुखः। भद्रं नाम मङ्गलम्। भद्रं मुखं यस्य सः भद्रमुखः, मङ्गलमुखः, शुभमुखः इत्यर्थः। जयत्वार्यः, जयतु रावणान्तकः। एते पुरोहिताः कञ्चुकिनः पुत्रकस्य मे विजयघोषं वर्धयन्तः आशीर्भिः पूजयन्ति। पुरोहिताश्च सन्ति, कञ्चुकिनः तत्र अन्तःपुरे ये कार्यं कुर्वन्ति ते पुत्रकस्य मे। अभिलषितः पुत्रः पुत्रकः इति कप्रत्ययः तस्य अर्थविशेषे भवति। पुत्रकः विजयघोषं वर्धयन्तः आशीर्भिः पूजयन्ति। सुमित्रापि वदति प्रकृतयः परिचारकाः सज्जनाश्च पुत्रकस्य मे विजयं वर्धयन्ति। तत्र तिसॄणामपि मातॄणां चतुर्ष्वपि पुत्रेषु समाना प्रीतिरासीत्। मम पुत्रकः मम पुत्रकः इत्येव भावना। अतः एवं कथ्यते। नेपथ्ये भो भोः जनस्थानवासिनः तपस्विनः शृण्वन्तु शृण्वन्तु भवन्तः। हत्वा रिपुप्रभवम् अप्रतिमं तमौघं सूर्योऽन्धकारमिव शौर्यमयैर्मयूखैः
सीतामवाप्य सकलाशुभवर्जनीयां रामो महीं जयति सर्वजनाभिरामः। अयं रामः सर्वजनाभिरामः। अभिरामः इत्यस्य प्रीतिविषयः इत्यर्थः, सुन्दरः इत्यर्थः। सर्वजनाभिरामः रामः महीं जयति। रिपुप्रभवम् अप्रतिमं तमौघं हत्वा। रिपोः प्रभवति इति रिपुप्रभवम्, शत्रोः उद्भूतम्, अप्रतिमम् अविद्यमाना प्रतिमा यस्य तत् अप्रतिमम्, तस्य प्रतिमा एव नास्ति, समानं किमपि नास्ति। तमौघम्, तमसाम् ओघम्, ओघ शब्दस्य अर्थद्वयं वर्तते। एकः अर्थः प्रवाहः इति। यदा कश्चित् वाग्मी वदति तदानीम् ओघः न परिहरणीयः इति। सः वाक्प्रवाहः निरर्गां प्रवहतु इति वदामः। एवम् ओघशब्दस्य वृन्दार्थः वर्तते, समूहार्थः। अत्र समूहार्थः स्वीकार्यः। तमौघं, तमसां वृन्दं, रिपुप्रभवं, शत्रोः प्रभवं हत्वा निवार्य। तत्र उपमां ददाति। सूर्यः अन्धकारमिव शौर्यमयैः मयूखैः। मयूखः किरणः, किरणोऽस्त्रमयूखांशु गभस्ति गृणिगृष्टयः इत्यपरः। मयूखः किरणः। शौर्यमयैः मयूखैः सूर्यः अंधकारं यथा नाशयति तथा रामः तमौघं नाशितवान्। सीतामवाप्य सकलाशुभवर्जनीयां, सकलानि अशुभानि तस्यां वर्जितानि, न किमपि अशुभं तस्यां वर्तते। तथा सकल अशुभवर्जनीयां सीताम् अवाप्य रामः महीं जयति। मही भूमिः, भूमिं जयति। महे पुत्रस्य मे विजयघोषणा वर्धते। इदानीं माता कैकेयी अतीव सन्तुष्यति। मम पुत्रकस्य विजयघोषणा, जनैः क्रियमाणा विजयघोषणा वर्धते, अधिकी भवति, अधिकी भवति। ततः प्रविशति कृताभिषेकः रामः सपरिवारः। आलोके आकाशे विलोक्य मोस्तात्। तस्मिन् क्षणे रामः पितरं दशरथं स्मरति। पितुः एतादृशी आशा आसीत्। रामम् अभिषिक्तं गजारूढं रामम् उत्सवे आगच्छन्तं द्रक्ष्यामि इति। किन्तु तस्य आशा पूर्णा न अभवत्। इदानीं तु रामः अभिषिक्तः, राज्याधिकारी वर्तते। पितः तव मनसि या आशा आसीत् सा इदानीं सम्पन्ना इति पितरं प्रति वदति। स्वर्गेऽपि तुष्टिमुपगच्छ विमुञ्च दैन्यं कर्म त्वयाभिलषितं मयि यत्तदेतत् राजा किलास्मि भुवि सत्कृतभारवाही धर्मेण लोकपरिरक्षणमभ्युपेतम्। हे पितः, ओ ताता, ताता शब्दस्य पिता इत्यर्थः। तातस्तु जनकः पिता इत्यपरः। भो ताता, भो पितः, स्वर्गेऽपि तुष्टिमपगच्छ। इदानीं त्वं भूलोके नासि, स्वर्गे असि। तत्रैव स्थित्वा तुष्टिं प्राप्नुहि, सन्तोषं प्राप्नुहि। स्वर्गेऽपि तुष्टिमुपगच्छ दैन्यं विमुञ्च। अभो, मया रामः अरण्यं प्रेषितः,
कष्टे क्षिप्तः विपरीक्षिप्तः इति स्वभावतः दशरथस्य मनसि दैन्यम् आसीत्। तादृशं दैन्यं युञ्ज त्यज। त्वया अभिलषितं कर्म यत् तदेतत् मयि जातम्। एतदपेक्षितं तव रामस्य अभिषेकः भूयादिति। तदिदानीं सम्पन्नम्। राजा किलास्मि भुवि सत्कृत भारवाही। सत्कारेण अहं राज्यभारस्य वहनं करोमि। भारं वहति इति भारवाही। धर्मेण लोकपरिरक्षणम् अभ्युपेतम्। अहम् अभ्युपेतुम् अभ्युपगमः अंगीकारः इत्यर्थः। मया एतद् अंगीकृतं। धर्मेण लोकस्य परिरक्षणं करोमि। धर्मं विरुद्ध्य किमपि न करोमि। धर्मेण लोकपालनं करोमि। भरतः वदति अधिगत नृपशब्दं धार्यमाणातपत्रं विकसित कृतमौलिं तीर्थतोयाभिषिक्तं गुरुम् अधिगतलीलं वन्द्यमानं जनौघैः नवशशिनमिवार्यं पश्यतो मे न तृप्तिः। आर्यं ज्येष्ठभ्रातरं पश्यतः मम वीक्षमाणस्य मम तृप्तिरेव नास्ति। यावदपि वीक्षे अधिकं द्रष्टव्यम् इत्येव मनसि जायते। अलम् इति कदापि भावना न भवति। पश्यतो मे तृप्तिः नास्ति। कीदृशः रामः, कीदृशः आर्यः? अधिगत नृपशब्दम्। इदानीं तस्मिन् अयं राजा उत्तरकोसलेश्वरः इति पदं स्थितम्। अधिगत नृपशब्दम्। धार्यमाण आतपत्रं, श्वेतातपत्रं तस्य उपरि इदानीं धारयन्ति। धार्यमाण आतपत्रं विकसित कृतमौलिं। विकसितः मौलिः नाम किरीटं। विकसित सित विकसित कृतमौलिं तादृश किरीटं तस्य शिरसि शोभते। तीर्थतोय अभिषिक्तं। तोयं नाम जलं। तीर्थजलेन अयम् अभिषिक्तः अस्ति। गुरुम् अधिगतलीलं। नृपस्य यः विलासः वर्तते, या लीला वर्तते, सा तस्मिन् दृश्यते। सः अधिगत नृपलीलम्, अधिगतलीलं वन्द्यमानं जनौघैः। जनानाम् ओघाः वृन्दानि, जनवृन्दैः वन्द्यमानं नमस्क्रियमाणं। नवशशिनम् इव आर्यं पश्यतः। नवशशिनम् इव उदयमानं चन्द्रं। नवशशिनं तं दृष्ट्वा जनाः आनन्दन्ति। यावदपि दृश्यतां तत्र तृप्तिः न जायते। तथैव नवशशिनम् इव आर्यं पश्यतः मे तृप्तिः नास्ति। शत्रुघ्नः वदति एतदार्याभिषेकेन कुलं मे नष्टकल्मषं पुनः प्रकाशतां याति सोमस्येवोदये जगत्। आर्यस्य अभिषेकेन मे एतत् कुलं नष्टकल्मषम्। सूर्यवंशे एवं जातं। काचन स्त्री स्वपुत्रस्य कृते ज्येष्ठपुत्रं वनाय प्रेषयित्वा राज्यम् अभिललाश इति कलङ्कः आसीत्। तादृशः कलङ्कः इदानीं दूरीभूतः। नष्टकल्मषं मम कुलम्। अतः सोमस्य उदये जगदिव। जगति सर्वत्र अन्धकारः भवति। चन्द्रः उदयते तदा सर्वत्र प्रकाशः भवति। अन्धकारः दूरीभवति। एवं सोमस्य उदये, चन्द्रस्य उदये यथा
सर्वमपि स्पष्टं भवति, निर्दोषं भवति। तथा रामस्य अभिषेकेन मम कुलमपि निर्दोषं जातम्। पुनः प्रकाशतां याति सोमस्य मुनये जगते। वत्स लक्ष्मण, अधिगतराज्यः अहमस्मि, दिष्ट्या भवान् वर्धते। दिष्ट्या इत्यस्य सुदैवेन भवान् वर्धते। तदा काञ्चुकीयः प्रविश्य वदति, जयतु महाराजः, एष खलु तत्र भवान् विभीषणो विज्ञापयति सुग्रीव नील मैन्द जाम्बव जाम्बवद् हनुमत् प्रमुखाः च अनुगच्छन्तः विज्ञापयन्ति दिष्ट्या भवान् वर्धते इति। एतान् सर्वान् कविः रङ्गस्य उपरि न आनीतवान्। नाटके यदि बहूनि पात्राणि भविष्यन्ति तत् कष्टं भवति नाटकं रङ्गे प्रयोक्तुम्। अतः तेषां नामानि उक्त्वा ते सर्वेपि भवन्तं वर्धयन्ति तव विजयघोषं कुर्वन्ति। तत्र भवान् विभीषणो विज्ञापयति सुग्रीवः नीलः मैन्दः जाम्बवान् हनुमान् इति एतत् प्रमुखाः च अनुगच्छन्तः विज्ञापयन्ति दिष्ट्या भवान् वर्धते इति। सहायानां प्रसादात् वर्धते इति कथ्यताम्। रामस्य विनयोक्तिः। भवान् वर्धते इति सर्वे वदन्ति, किन्तु अहं वर्धे सहायानां भवताम् अनुग्रहेण, न अन्यथा, न स्वयम् इति तेषां प्रामुख्यं दर्शयति। सहायानां प्रसादात् वर्धते इति कथ्यताम्। यदा ज्ञापयति महाराज, धन्या खल्वस्मि इमम् अभ्युदयम् अयोध्यायां प्रेक्षितुम् इच्छामि। अत्र ऋष्याश्रमे एतादृश रामाभिषेकेण अभिवृद्धिः दृष्टा, किन्तु तादृशीम् अभिवृद्धिं पुनः अयोध्यायां द्रष्टुम् इच्छामि। तत्रापि बहवः भवन्ति, ते सर्वे जनाः पश्यन्तु रामम् अभिषिक्तम्। द्रक्ष्यति भवति, पश्यन् तद्भविष्यति। अये प्रभाभिः वनमिदम् अखिलं सूर्यवत् प्रतिभाति। तत्र विमानम् आगतं, पुष्पकविमानम् आगतं। तादृश विमानस्य प्रभया सर्वमपि वनं, सर्वमपि अरण्यं शोभते। अतः वदति प्रभाभिः वनमिदम् अखिलं सूर्यवत् प्रतिभाति। सूर्य इव इति सूर्यवत्, सूर्यवत् प्रतिभाति विभाव्य। आह ज्ञातं संप्राप्तं पुष्पकं दिवि रावणस्य विमानं। दिवि इत्युक्ते आकाशे एतत् पुष्पकं विमानम् आगतम्। अतः एतादृशी प्रभा कृतसमयमिदं स्मृतमात्रम् उपगच्छति इति। विशिष्टं विमानम्, इदानीं तादृशानि विमानानि न सन्ति। विमानानां क्वचित् स्थापने एव समस्या, स्थलं नास्ति। एर्पोर्ट् इति विमानपत्तनं वर्तते, तत्र स्थानं न भवति विमानस्य अवतरणाय स्थानाय। अतः पुष्पकविमानस्य को विशेषः इति चेत्, इदानीं कार्यम् अवस्थितं, त्वं गच्छ इति चेत् अदृश्यं भवति। पुष्पक आगच्छ इति वयं सङ्कल्पं कुर्मः चेत् स्वयम् आगच्छति तत्र। अतः इदानीं स्थापनस्य समस्या, पार्किङ्ग् प्राब्लम् तत् नासीत्। इदानीं स्मृतम्, अतः आगतम्। सम्प्राप्तं पुष्पकं दिवि रावणस्य विमानं। कृतसमयम् इदं, समयशब्दस्य कण्डीशन् इत्यर्थः।
तादृश नियमेन तत् अदृश्यमासीत् इदानीं सङ्कल्पः कृतः आगतः गतसमयमिदं स्मृतमात्रम् उपगच्छति इति तत् सर्वैः आरुह्यताम् यावन्तः वर्तन्ते तावन्तः सर्वेपि आरुह्य उपवेशनस्थानं पीठं नास्ति इति चिन्ता नास्ति यावन्तः जनाः आगच्छन्ति तावन्ति पीठानि पुष्पविमाने उत्पद्यन्ते सर्वैरारुह्यताम् सर्वे आरोहन्ति अद्यैव यास्यामि पुरीम् अयोध्याम् सम्बन्धिमित्रैरनुगम्यमानः अद्यैव पश्यन्तु च नादरास्त्वाम् चन्द्रं सनक्षत्रं विबोधयस्तम् रामः वदति अद्यैव यास्यामि पुरीम् अयोध्याम् अयोध्यापुरीं यास्यामि गमिष्यामि सम्बन्धिमित्रैः सम्बन्धिभिः मित्रैश्च सम्बन्धिनश्च मित्राणि च सम्बन्धिमित्राणि तैः सम्बन्धिमित्रैः अनुगम्यमानः अद्यैव अयोध्यां यास्यामि लक्ष्मणः वदति अद्यैव पश्यन्तु च नादरास्त्वाम् नगरे भवाः नादराः नादराः पौराः त्वाम् अद्यैव पश्यन्तु वीक्षन्ताम् कथं चन्द्रं सनक्षत्रमिवोदयस्थम् उदयशब्दस्य पूर्वस्यां दिशि वर्तमानः पर्वतः उदयपर्वतः इति कथ्यते उदयपर्वतस्य उपरि चन्द्रः दृश्यते खलु यदा चन्द्रः दृश्यते तदा बहूनि नक्षत्राणि च तत्र भवन्ति तथा यदा रामः आगच्छति तेन साकम् अन्ये सर्वेपि वर्तन्ते ते सर्वे नक्षत्रवत् रामः पूर्णचन्द्रवत् चन्द्रं सनक्षत्रम् इव उदयस्थम् एवं नाटकं परिसमाप्यते तत्र भरतवाक्यम् इति श्रूयते भरतशब्दस्य नटः इत्यर्थः भरतस्य ये ये शिष्याः आसन् ते सर्वे भरताः सर्वे नटाः एकस्यां पङ्क्तौ स्थित्वा इदं वदन्ति भरतवाक्यं नाटकस्य अन्ते सर्वेपि तत्र स्थित्वा वदन्ति तस्मात् तस्य भरतवाक्यं नटानां वाक्यं यथा रामश्च जानक्या बन्धुभिश्च समागतः तथा लक्ष्म्या समायुक्तो राजा भूमिं प्रशास्तुनः रामः जानक्या बन्धुभिश्च समागतः संगतः मिलितः तथा अस्माकं राजा इदानीं यदा नाटकम् अभिनीयते तस्मिन् काले स्थितः राजापि लक्ष्म्या समायुक्तः यथा रामः सीतया समायुक्तः तथा राज्यलक्ष्म्या समायुक्तः राजा नः राजा अस्माकं राजा भूमिं प्रशास्तु भूमिं पालयतु इति अस्य प्रतिमानाटकस्य समाप्तिः भवति 7 अंकेषु तत्र यद्यपि भासेन रामायणविषये कृतम् अन्यत् नाटकं वर्तते अभिषेकनाटकं तत्रैव इयमपि कथा पुनः कथ्यते अल्पव्यत्यासेन तत् कथ्यते किन्तु रामायणस्य विषये एकं नाटकम् अत्र विवरणीयम् इति अभिप्रायः आसीत् अतः प्रतिमानाटकम् अत्र समाप्तम् एतदुत्तरं भासेन महाभारत आश्रयेण कानिचित् रूपकाणि रचितानि पञ्चरात्रं दूतवाक्यं
मध्यमव्यायोगः दूतघटोत्कचं कर्णभारः कर्णभारम् ऊरुभङ्गम् इति नाटकानि रचितानि। अतः पूर्वं तु उदयनकथाधारेण अस्माभिः प्रतिज्ञायुगन्धरायणं सप्तमासो दत्तम् इति नाटकद्वयं वीक्षितं। ततः रामायणकथाधारेण प्रतिमानाटकं दृष्टम्। अतः महाभारतस्य विषये भासेन रचितम् एकं नाटकम् अत्र विचारयामः इति इच्छा अस्ति। अतः तत्र पञ्चरात्रम् अहं स्वीकरिष्यामि। किमर्थं पञ्चरात्रमेव स्वीक्रियते इति चेत् पञ्चरात्रे दुर्योधनस्यापि चारित्रं विभिन्नम्। सः तथा दुष्टः नास्ति। शकुनिना प्रेर्यमाणः किञ्चित् दौष्ट्यम् अथवा वञ्चकत्वं प्रदर्शयति, किन्तु सः गुणेन दुष्टः इति न भाति। तस्मिन् नाटके पञ्चरात्रनाटके तेन पाण्डवेभ्यः अर्धं राज्यं दीयते, यथा प्रतिज्ञं दीयते इति एवं विशेषः तत्र दृश्यते। अतः पञ्चरात्रमेव गृह्णीमः इति मम अभिलाषः। पञ्चरात्रे त्रयः अङ्काः सन्ति। कथायाः को विशेषः इति चेत् पाण्डवैः वनवासः कृतः, अज्ञातवासः कर्तव्यः इति ते विराटनगरे वसन्ति। विराटपर्व महाभारते यथा वर्तते तथा। तस्मिन् काले अत्र दुर्योधनः यज्ञं करोति, महान्तम् एकं यज्ञम् आचरति। तादृश यज्ञाचरणस्य अन्ते गुरुं द्रोणाचार्यं पृच्छति, दक्षिणा स्वीक्रियतां, यदि इष्यते तदुच्यताम् अहं ददामि। अवश्यं तथा करोषि खलु, मया यथा उच्यते तथा करोमि। तर्हि पाण्डवेभ्यः अर्धं राज्यं दीयताम् इति द्रोणः वदति। तदा शकुनिः मध्ये प्रविश्य, एवं वञ्चना क्रियते खलु गुरुभिः, दक्षिणा दीयताम् इति चेत् एवम् उच्यते, नेष्यते चेत् न दीयताम् इति। दुर्योधनस्तु किं कर्तव्यम् इति आलोचयति। तदा शकुनिना एकः उपायः कृतः। यदि पञ्चरात्रे पञ्चभिः रात्रिभिः तस्मात् पूर्वं पाण्डवानां स्थितिः
भवद्भिः सूचयिष्यते तदा राज्यस्यार्थं प्रदास्यति किल। वर्षेण दीर्घेण वर्षेण स्पशैः सह गूढचारिभिः सह प्रयत्नं कुर्वाणः दुर्योधनः पाण्डवानां स्थितिं न ज्ञाति। इदानीं पञ्चभिः दिनैः तत् तेषां वार्ता ज्ञायताम् इति वदति खलु एतत् साध्यम् इति कृत्वा एतत् अभ्युपगन्तुं न शक्यते इत्येव कथ्यते। किन्तु तस्मिन् काले कश्चन दूतः आगच्छति। दूतः आगत्य वार्तां कथयति। विराटस्य नगरे कीचकाः केनचित् अज्ञातेन मारिताः। सः कः इति न ज्ञायते, किन्तु रात्रौ ते मारिताः। तदानीं भीष्मः आलोचयति, कीचकं हन्तुं भीमादन्यः कोऽपि न शक्नोति अस्मिन् जगति। अतः भीमः तत्र भवेत्। भीमः तत्र भवति चेत् पाण्डवाः अपि तत्र भवन्ति इति आलोच्य द्रोणं प्रति कथयति। अभ्युपगम्यतां पञ्चरात्रम् अभ्युपगम्यतां पञ्चभिः रात्रिभिः वयं तेषां प्रवृत्तिं वदिष्यामः। अभ्युपगम्यते तदा ते कथयन्ति, दुर्योधन विराटेन अपराधं। किमपराधं? त्वया यज्ञः आचरितः, सर्वे नृपाः आहूताः, सर्वे नृपाः आगताः विराटं विना, विराटस्तु न आगतः। अतः यज्ञ अनागमनं निमित्तीकृत्य तस्य राज्ये गत्वा दण्डार्थं तस्य गावः गृह्यन्तः, गोग्रहणं क्रियते। एवं ते तत्र आगच्छन्ति। एवं यदा आगच्छन्ति तदा बृहन्नलारूपेण स्थितः अर्जुनः उत्तरेण सह आगत्य अर्जुनरूपेण पुरस्तात् आगच्छति। तदा ज्ञायते अर्जुन एव। एवञ्च पञ्चभिः रात्रिभिः अयं द्रोणः पाण्डवान् सन्दर्शितवान् इति कारणेन तस्मै दक्षिणारूपेण पाण्डवेभ्यः राज्यार्थं दीयते इति कथा तत्र कथ्यते। अतीव स्वरसरूपेण कथ्यते। अतः इयं कथा मया गृह्यते। पञ्चरात्रं नाम नाटकम् अत्र गृह्यते। यथा भासस्य सम्प्रदायः अस्ति तथा नान्दीपद्ये सः मुद्रालङ्कारं प्रयुङ्क्ते इति। अयमेव तस्य विशेषः। नान्दीपद्ये मुद्रालङ्कारं दर्शयति। तत् कथमिति अद्य चिन्तयामः। द्रोणः पृथिव्यर्जुन भीमदूतो यः कर्णधारस्य कुलीश्वरस्य दुर्योधनो भीष्म युधिष्ठिरः सह पायात् विराट् उत्तरगोऽभिमन्युः। नान्दीपद्यं तत्र नाटकस्य सर्वेषां पात्राणां नामानि आगतानि, किन्तु एतत् सर्वं विष्णोः अथवा कृष्णस्य वर्णनारूपेण वर्तते।
कथमिति चेत् द्रोणः इति कथ्यते। द्रोणशब्दस्य उडुपम् इत्यर्थः, नौका इत्यर्थः। अत एव कन्नडभाषायां द्वन्ने तत्र तादृशं वर्तते, बोट् इत्यस्य रूपेण वर्तते इति ध्वनि। द्रोणशब्दस्य तद्भवरूपं तत्। एवम् अयं विष्णुः संसारसागरस्य नौकायते, नौकारूपेण वर्तते कृष्णः इति द्रोणः। पृथिवी अर्जुन भीम दूतः, पृथिव्यां तस्य दूताः अर्जुनाः श्वेताः स्वच्छाः भवन्ति, कदाचित् भीमाः भवन्ति, भयङ्कराः भवन्ति। तादृशः यः कर्णधारः शकुनीश्वरस्य इति। शकुनि शब्दस्य पक्षी इत्यर्थः। शकुन्त पक्षी, शकुनि इति इत्येव होरः वर्तते। शकुनिः इत्यस्य पक्षी इत्यर्थः। शकुनीश्वरः गरुडः, गरुडस्य कर्णधारः। कर्णधारः इति न्याविगेटर् इति आङ्ग्लभाषायां वर्तते। कर्णधारः इत्यर्थः। शकुनीश्वरस्य कर्णधारः तादृशं गरुडं यः वाहयति इत्यर्थः। दुर्योधनः दुःखेन युध्यते इति दुर्योधनः। येन साकं योद्धुम् अतीव कष्टं सः दुर्योधनः। कृष्णेन साकं कः योद्धुं शक्नोति? अतीव कष्टं खलु। दुर्योधनः। भीमयुधिष्ठिरः, भीमं भयङ्करं यद्युद्धं तत्र तादृश युद्धे स्थिरः भवति। भीमयुधिष्ठिरः सः। पायात् विराट्, स एव विष्णुः विराट् पुरुषः। सहस्रशीर्षः पुरुषः, सहस्राक्षः सहस्रपात्, विराट् पुरुषः। विराट् उत्तरगः, उत्तरं गच्छति। उत्तरायणे सूर्यनारायणः गच्छति उत्तरं दिशं प्रति। उत्तरगः। अभिमन्युः सर्वान् प्रति। मन्युशब्दस्य यज्ञः इत्यर्थः वर्तते। इन्द्रस्य शतमन्युः इति पदं वर्तते। शतम् अश्वमेधयागाः तेन कृताः इति। एवमत्र अभिमन्युः सर्वदा यज्ञं प्रति वर्तमानः। यज्ञो वै विष्णुः इति श्रुतिः। तस्मात् अभिमन्युः अयं कृष्णः इति सः पायात्, सः अस्मान् रक्षेत् इत्यर्थः। एवम् इदं नाटकम् आरभते भासः। अतः अस्य नाटकस्य अतीव सुन्दराः सन्दर्भाः भवन्ति। तान् आगामिनि शनिवासरे वीक्षिष्यामहे। सर्वेभ्यः नमः।